अक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिर्वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्माभिः इदानीं प्रथमाध्यायस्य प्रथमपादस्य नवेति विभाषा इत्याख्यं सूत्रं पठ्यते। अस्मिन् शास्त्रे इदं प्रकरणं तावत् संज्ञाप्रकरणम् आरब्धं वर्तते आचार्येण। तत्र संज्ञाकरणं कथं करोति सूत्रकारः इति यदि परिशीलयामः तदा ज्ञायते। क्वचित् अदेङ्गुणः दाधाक् घुदाप् इत्यादिषु शब्दस्य शब्दसंज्ञां करोति, शब्दस्य शब्दरूपां संज्ञां करोति खलु। एवमस्ति वा? दा इति रूपस्य धा इति रूपस्य घु इति संज्ञा, अकारस्य गुणसंज्ञा, एकारस्य गुणसंज्ञा, ऐकारस्य वृद्धिसंज्ञा इति शब्दस्य शब्दसंज्ञां करोति। शब्दरूपस्य संज्ञा अपि शब्दरूपः, संज्ञे अपि शब्दरूप एव। एवं खलु? संज्ञा शब्दरूपा संज्ञा, शब्दरूपश्च संज्ञी एवमस्ति। अतः शब्दस्य शब्दसंज्ञां शास्ति क्वचित्, क्वचित् अर्थस्य शब्दसंज्ञां शास्ति। यथा कर्तुरीप्सिततमं कर्म, कर्तुरीप्सिततमम् अन्यः चकारः। तत्र कर्तुरीप्सिततमं कर्म, आधारोऽधिकरणम् इत्यादिषु शब्दस्य शब्दसंज्ञा नास्ति, अपि तु अर्थस्य शब्दसंज्ञा अस्ति। एवं वा? कारकरूपस्य अर्थस्य कर्म इति संज्ञां शास्ति, करण इति संज्ञां शास्ति। एवं अर्थस्य संज्ञां शास्ति क्वचित्। अस्ति वा एवं? नो चेत् तत्र विशिष्टस्य एकस्य शब्दस्य एव संज्ञा स्यात्, तथा नास्ति खलु। सूत्रकारः संज्ञाप्रणयन सन्दर्भे तत्र कर्म इति एकस्य संज्ञां शास्ति चेत् कारकविशिष्टस्य संज्ञां शास्ति। तत्र कस्यचित् शब्दस्य उल्लेखः नास्ति। ईदृशस्य शब्दस्य कर्म इति संज्ञा भवति, ईदृशस्य शब्दस्य करणम् इति संज्ञा भवति इति करोति सूत्रकारः। तत्र अर्थस्य संज्ञां शास्ति। एवं च शब्दस्य शब्दसंज्ञा क्वचित्, अर्थस्य शब्दसंज्ञा क्वचित्। इदानीं नवेति विभाषा इति एकं सूत्रं वर्तते, यत्र अर्थस्य अर्थसंज्ञां शास्ति। इत्युक्ते तत्र न इति व इति विभाषा एवमस्ति वा? नवेति विभाषा इत्यत्र तत्र निषेध अन्यत् विकल्पः इति अनयोः विभाषार्थकः संज्ञा भवति, विभाषार्थिका संज्ञा भवति। इत्युक्ते नाम तत्र आग्रहः न भवति। यत्र क्वचित् विभाषा इति पदेन निषेधविकल्पयोः भानं भवति, क्वचित् अन्यतरस्याम् इति पदेन तद्भानं भवति, क्वचित् वा इति पदेन तद्भानं भवति। एवं खलु? संज्ञायाः अपि नियमः नास्ति, संज्ञनः अपि नियमः नास्ति, केवलस्य अर्थस्य ग्रहणं करोति। अनेनैव शब्देन विकल्पः ग्राह्यः इति नास्ति खलु। यत्र यत्र विकल्पः भवति क्वचित् सूत्रकारः किं करोति, क्वचित् अन्यतरस्याम् इति पदम् उपन्यस्यति, क्वचित् वा इति वदति, क्वचित् विभाषा इति वदति,
क्वचित् आचार्याणां नामस्मरणं करोति, पूर्वाचार्याणां नामस्मरणं भवति, लोपः शाकल्यस्य इत्यादि। तत्रापि पाक्षिकः स विधिः पाक्षिकः इति ज्ञायते खलु, क्वचित् भवति क्वचित् न। एवं च विकल्पविधानार्थं विभाषाविधानं यत् करोति सूत्रकारः, शब्दस्य शब्दसंज्ञा अपि नास्ति, अर्थस्य शब्दसंज्ञा अपि नास्ति, अपि तु साक्षात् अर्थस्य अर्थसंज्ञां शास्ति। तत्र साक्षात् अर्थस्य उपादानं शब्दं विना कर्तुं न शक्यते इति कारणेन नान्तरीयकतया तत्र शब्दानाम् उपादानं वर्तते। केवलस्य अर्थस्य उपादानं कर्तुं न शक्यते शब्दं विना खलु। शब्दं तत्र अर्थस्य ग्रहणं कथं शक्यते, कर्तुं न शक्यते। अतः येन केनचित् शब्देन तत्र अर्थस्य भानं कर्तव्यम् इति कृत्वा नान्तरीयकतया शब्दस्य उपयोगः भवति तत्र, नो चेत् तत्र अर्थस्यैव ग्रहणं मुख्यम्। एवमस्ति वा? अर्थस्य अर्थसंज्ञा इति, शब्दस्य शब्दसंज्ञा, अर्थस्य शब्दसंज्ञा, अर्थस्य अर्थसंज्ञा इत्युक्ते नवेति विभाषयति इदं सूत्रं कीदृशं वर्तते इति चेत् अर्थस्य अर्थसंज्ञा सूत्रम्। अवगतं वा? एतत् कथं ज्ञायते? इदं सूत्रम् अर्थस्य अर्थसंज्ञां शास्ति इति कथं ज्ञायते इति पश्यामः। लोके यत्र यत्र इतिकरणं भवति तत्र तत्र अर्थस्य विपर्यासः भवति। उदाहरणार्थं लोके गौः इति उच्यते चेत् कस्य भानं भवति? अस्य पदार्थस्य भानं भवति। एवं वा? गौः इति यदा वदामः तदा अस्य पशोः भानं भवति। यदि गौपदेन सह इति शब्दम् उच्चारयामः, गौः इति, तदा कस्य भानं भवति? द्रव्यस्य भानं भवति वा? द्रव्यस्य भानं भवति वा? गौः प्लस् इति शब्दस्य भानं भवति। यदा गौः शब्दस्य उच्चारणं कुर्मः तदा कस्य भानं भवति इति चेत् गौः इत्यस्यैव भानं भवति, गकार औकार विसर्गस्य भानं भवति खलु। पूर्वं कथमासीत्? गौः इति पद उच्चारणमात्रेण तत्र पशोः भानं भवति स्म बुद्धौ। पशुपदार्थः प्रतिभाति स्म। इदानीं यदा इति शब्देन सह गौः शब्दस्य उच्चारणं यदा कुर्मः तदा गकार औकार विसर्गरूपस्य शब्दस्यैव भानं भवति। किं जातम् अत्र? अर्थस्य विपर्यासः जातः खलु। गौः पदस्य अर्थः कः आसीत्? अयं पशुपदार्थः आसीत्। अर्थस्य विपर्यासः जातः इत्युक्ते अर्थस्य विपर्यासः केन जातः? इति शब्दमहिम्ना जातः। इदानीं गौपदस्य यः अर्थः आसीत्, गौपदार्थस्य यः अर्थः आसीत्, तस्मात् अर्थात् प्रत्याव्य इति शब्दः किं करोति? स्वरूपे अवस्थापयति। इति शब्दस्य उच्चारणेन किं जातम् इति चेत्, इति शब्दः किं करोति? शब्दस्य यः मुख्यः अर्थः भवति तस्मात् अर्थात् शब्दं प्रत्याव्य अपकृष्य स्वरूपे अवस्थापयति। स्वरूपः कः? गौः इत्यस्य वर्णात्मकः अयं गकार औकार विसर्गः। शासनादिमत् गौः, शासनादिमत् पदार्थः नास्ति। शासनादिमत् पदार्थः इदानीम् इति शब्देन सह यदा गौशब्दोच्चारणं भवति तदा न भवति। विना इति शब्दं यदि कुर्मः प्रयोगं, विना इति शब्दं गौः उच्चारणं कुर्मः तदा शासनादिमत् पदार्थस्य भानं भवति। अस्मिन् शास्त्रे कथमस्ति नियमः? शास्त्रे कथमस्ति नियमः? गौः इति उच्चारणमात्रेण ककार औकार विसर्गाः एव भान्ति खलु। किमर्थं? स्वं रूपं शब्दस्य शब्दसंज्ञा इति नियमः अस्ति इति कारणे। अस्मिन् शास्त्रे
गोः इति पदार्थस्य यः मुख्यः अर्थः लोके प्रसिद्धः पशुरूपः तस्य अर्थः नैव स्वीकार्यः अपितु गकार उकार विसर्गात्मकः वर्णात्मकः एव अर्थः ग्राह्यः इति स्वं रूपं शब्दस्य शब्दसंज्ञा इति नियमः। अनेन नियमेन गौः इति शब्दस्य शास्त्रे कथं व्यवहारः भवति? वर्णात्मकः एव व्यवहारः, न तु गोशब्देन अथवा गौः शब्देन पशोः भानं। अत्र यदि इतिकरणं कुर्मः चेत् गौः प्लस् इति शास्त्रे इदानीं कस्य अर्थः भवति? कः अर्थः स्वीकार्यः भवति? गौः इति शास्त्रे उच्चार्य तदनन्तरम् इति शब्देन इति शब्दमपि उच्चारयति चेत् सूत्रकारः तर्हि गौः इति वचनात् अत्र पशोर्भानं भवति शास्त्रे अपि। अवगतं वा? नाम लोके यः मुख्यः पदार्थः शब्दस्य तत्र इतिकरणः प्रयुज्यमानः किं करोति? प्रसिद्धात् अर्थात् तम् अर्थं प्रत्याव्य स्वरूपे अवस्थापयति, वर्णरूपे स्वरूपे अवस्थापयति। अयं लोके व्यवहारः। शास्त्रे कथं? शास्त्रे प्रसिद्धः अर्थः कः शब्दस्य इति चेत् स्वरूप एव। शब्दस्य स्वं रूपमेव संज्ञा इति उक्तत्वात् शब्दस्य अर्थः कः इति चेत् वर्णात्मकः स एव। अयं प्रसिद्धः शास्त्रे। अत्र इतिकरणः प्रयुज्यमानः किं करोति? स्वरूपात् वर्णरूपात् प्रत्याव्य अर्थरूपे उपस्थापयति, द्रव्यरूपे उपस्थापयति। अवगतं वा? एतत् किमर्थं व्याख्यानं क्रियते इदानीम् अस्माभिः इति चेत् अस्मिन् सूत्रे किमस्ति? न वेति विभाषा इति अस्ति। इति शब्दः तत्र पठितः वर्तते, अस्ति वा? इदानीम् इति शब्दः पठितः इति चेत् अर्थः कः? अत्र स्वरूपग्रहणं न कार्यम्, अर्थस्य ग्रहणं कार्यम् इत्यर्थः। एवं वा? न वा इति विभाषा इति अस्ति। इदानीं न वेति विभाषा इति सूत्रं पश्यामः। तत्र किमस्ति? इति शब्दः कुत्र पठितः वर्तते? न वा इत्यस्य पश्चात्। इदानीं न इत्यस्य कः अर्थः? निषेधः। कथं ज्ञातं? यतः इति पदम् अन्ते वर्तते इति कारणेन। न प्लस् इति इत्युक्ते अर्थः, निषेधः। वा प्लस् इति इत्यस्य कः अर्थः? विकल्पः। इदानीं पश्यामः इति शब्दः, वृत्तिम् आदौ पश्यामः। इति शब्दः अन्ते व्याख्यातः भवति। नेति प्रतिषेधः, वा इति विकल्पः, तयोः प्रतिषेधविकल्पयोः विभाषा इति संज्ञा भवति। अत्र वृत्तिमध्ये किं किम् उक्तं? न इति प्रतिषेधः, न अर्थात् प्रतिषेधः, वा अर्थात् विकल्पः, तयोः विकल्प प्रतिषेधयोः किं भवति? प्रतिषेधविकल्पयोः विभाषा इति संज्ञा भवति। अत्र वृत्तिकारः इति शब्दं कतिवारं प्रयुङ्क्ते? त्रिवारं प्रयुङ्क्ते। नेति, वेति, विभाषेति इति एवं त्रिवारं प्रयुङ्क्ते। सूत्रे एकत्र एव दृश्यते खलु? वा इत्यस्य अनन्तरम् इति शब्दः दृश्यते। परं न इत्यत्रापि तस्य अन्वयः, वा इत्यत्रापि तस्य अन्वयः, विभाषा इत्यत्रापि तस्य अन्वयः शास्ति। वृत्तिकारः इति शब्दस्य उपयोगं कुत्र कुत्र करोति इति चेत् न इत्यत्रापि करोति, वा इत्यत्रापि करोति, विभाषा इत्यत्रापि करोति। न इति प्रतिषेधः, वा इति विकल्पः, विभाषा इति संज्ञा। एवं इति शब्दस्य प्रयोगं त्रिवारं करोति वृत्तिकारः, तस्य व्याख्यानं करोति। कथमेवं व्याख्याति एषः? वृत्तिः अवगता वा? प्रतिषेधविकल्पयोः विभाषा इति संज्ञा।
प्रतिषेधविकल्पयोः विभाषा इति संज्ञा। व्याख्यानं कुर्मः अग्रे। कः अभिप्रायः प्रतिषेधशब्दस्य, कः अभिप्रायः विकल्पशब्दस्य इति। अयं तावत् अत्र बोद्धव्यः यत् न इति वे इति वा इति विभाषा इति एवं त्रिवारम् इति शब्दस्य उपयोगः कथं भवति। एवम् इति कारणः अर्थनिर्देशार्थः। किमर्थम् इति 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 शास्ति इति चेत् नकारस्य अर्थः यः अस्ति प्रतिषेधः सग्राह्यः। वा इति शब्दस्य यः अर्थः वर्तते विकल्पः सग्राह्यः। अतः न इत्यस्य वा इत्यस्य संज्ञा नास्ति, अपि तु प्रतिषेधविकल्पयोः संज्ञा अस्ति। अवगतं वा? अर्थस्य संज्ञां शास्ति अत्र, न तु शब्दस्य। न इति शब्दस्य संज्ञा नास्ति, वा इति शब्दस्य संज्ञा नास्ति, अपि तु तयोः यः अर्थः प्रतिषेधरूपः विकल्परूपः तयोः अर्थयोः विभाषा इति संज्ञा भवति। एतत् कथं ज्ञातम् इति चेत् इति कारणः अर्थनिर्देशार्थः उपयुज्यते। इति कारणः इति शब्दस्य प्रयोगः अर्थनिर्देशार्थः क्रियते। तेन शब्दस्य ग्रहणं न कर्तव्यम् अपि तु अर्थस्य ग्रहणम् इति अर्थनिर्देशार्थः। न श्रूयते महोदय। हाँ, इति शब्दः सूत्रकारेण वृत्तिकारेण त्रिवारम् उपयुक्तं खलु। इति शब्दस्य अन्वयः तत्र न इत्यत्रापि कृतः, वा इत्यत्रापि कृतः, विभाषा इत्यत्रापि कृतः। कथम् इति शब्दस्य अन्वयः कथम् एवं त्रिवारं करोति इति चेत् मध्यमनिन्यायेन उभयमन्वयति। कुत्र कुत्र इति पदं मध्ये वर्तते, सूत्रस्य मध्ये इति पदं वर्तते। अग्रे किमस्ति? न वा इति अस्ति, अन्ते किमस्ति? विभाषा इति। एवं मध्यमनिन्यायेन उभयत्रापि अन्वयः अस्ति। न वा इति निपातसमुदायस्य अपि इति शब्दः तत्र अन्वयं प्राप्नोति। विभाषा इति पदस्यापि, विभाषा इति पदेनापि इति शब्दः अन्वयं प्राप्नोति। अतः मध्यमनिन्यायेन न इति वा इति प्लस विभाषा इति। अवगतं वा? मध्यमनिन्यायेन इति शब्दः उभयत्र अन्वयं प्राप्नोति। न वा इति पदे अपि देहली दीपक न्याय मध्यमणि न्याय समानमेव वा? समानं समानं समानं। देहली दीपक न्यायः मध्यमणि न्यायः समानः। अवगतं वा? आम्। विभाषा इति अर्थनिर्देशः। पूर्वं किं प्रदर्शितं वृत्तिकारेण? न इति प्रतिषेधः, वा इति विकल्पः, प्रतिषेधविकल्पयोः विभाषा इति संज्ञा इत्युक्तं खलु। वृत्तिकारः निषेधविकल्पयोः विभाषा इति संज्ञा भवति। विभाषा प्लस इति कः अर्थः भवति? विभाषा इति अर्थ। विकल्प इति अर्थः संज्ञारूपः वर्तते। तेन किं साधितम्? अन्यतरस्यां पर्यायवाचनां ग्रहणं भवति खलु। अस्य अर्थस्य वाचकाः ये शब्दाः भवन्ति, पर्यायवाचशब्दाः, तेषामपि ग्रहणं भवति अस्मिन् शास्त्रे। अन्यतरस्यां विभाषा वा एवं पूर्वाचार्याणां स्मरणं, पूर्वाचार्यस्मरणम् एवं एतैरपि विभाषा इति अर्थः ज्ञायते खलु। सर्वत्र विकल्पः सिद्ध्यति। कुतः? एते सर्वे अपि शब्दाः विकल्पार्थस्य वाचकाः खलु। अत्र बहुलम् इति न अन्तर्भवति वा महोदय? बहुलं विकल्पः नास्ति। बहुलम् इत्युक्ते अन्यदपि भवति। भवति न भवति एतावदेव विकल्पः। भवति न भवति एतावदेव विकल्पस्य अर्थः। बहुलम् इति तु अन्यदपि भवति तत्र।
क्वचित् विभाषा क्वचित् अन्यदेव इति क्वचित् अन्यदेव इत्यपि अस्ति क्वचित् नित्यं भवति क्वचित् अन्य विकल्पेन भवति एवं एवं अन्यतरस्यां विभाषा वा पूर्वाचार्यस्मरणम् एतत् सर्वं संगृहीतं भवति कथं विभाषा इति अर्थनिर्देशे विभाषा इत्यस्य यदि शब्दनिर्देशः नास्ति अयं तु अर्थनिर्देशः इति मन्यामहे तदा एतत् सर्वं सिद्ध्यति नो चेत् शास्त्रे यत्र यत्र विभाषा इति पदं भवति तत्रैव विकल्पः सिद्ध्यति खलु विभाषा इति यदि नवेति विभाषा इत्यत्र विभाषा इति शब्दस्य ग्रहणं न तु अर्थस्य तदा यत्र यत्र विभाषा इति पदम् उपयुज्य विकल्पः भवति तत्रैव विकल्पः भवेत् यत्र अन्यतरस्यामित्यनेन विकल्पविधानं भवति यथा अथवा यत्र वा इति शब्दमुच्चार्य यत्र विकल्पविधानं भवति तत्र सर्वत्र विकल्पविधिः न स्यात् विकल्पः सर्वत्र सिद्ध्यति कथम् इति चेत् विभाषा इति अर्थनिर्देशः कृतः इति कारणेन अवगतं वा? आम् इदानीं नवा इति एको निपातः अपि अस्ति अर्थः कः प्रतिषेधवाची अर्थः प्रतिषेधवाची सः नवा यथा नवा वक्तव्यम् उक्तार्थत्वात् इति भाष्ये बहुत्र दृश्यते ईदृशं वाक्यं नवा तत्तर्हि वक्तव्यं नवा वक्तव्यं क्वचित् न वक्तव्यम् इति वदति भाष्यकारः क्वचित् नवा वक्तव्यम् इत्यपि वदति नवा इत्यस्य कः अर्थः न इत्यर्थः निषेधः इत्यर्थः तादृशस्य ग्रहणं कृतं वा अत्र इति चेत् तस्य ग्रहणं नास्ति अत्र नवा इति निषेधार्थस्य निपातस्य ग्रहणं कृतं वा नवा इति एकः निपातः नवा इति एको निपातः अपि अस्ति प्रतिषेधवाची यथा नवा वक्तव्यम् उक्तार्थत्वात् इत्यादौ भाष्यवाक्ये तस्य यः ग्रहणं नास्ति अस्मिन् सूत्रे नवेति विभाषा इत्यत्र नवा प्लस इति इत्यत्र नवा इति एको निपातो वा इति चेत् न इति वा इति तत् द्विपदं तत् न प्लस वा इति पदद्वयं वर्तते तत्र न तु नवा इति एको निपातः कथं ज्ञातं नवा इति एको निपातः कुतो न संगृह्यते केवलः न इति निषेधवाची वा इति विकल्पवाची इति निपातद्वयस्य ग्रहणे किं मानम् इति प्रश्नः पृच्छ्यते चेत् तर्हि तस्य समाधानं यदि स्यात् यदि नवा इति एकनिपातस्य नाम निषेधवाचकस्य एकरूपनिपातस्य यदि ग्रहणं भवति तदा किं भवेत् विभाषादिक्समासे बहुव्रीहौ इति उच्यते इत्युक्त्वा न बहुव्रीहौ इत्यत्र तु पुनः प्रतिषेध उपादानम् अनर्थकं स्यात् इदानीं नवा इति एको निपातः तस्य कः अर्थः निषेधः नवा इति निषेधार्थकस्य यदि विभाषा इति संज्ञा भवति चेत् निषेधस्य विभाषा इति संज्ञा भवति चेत् विभाषादिक्समासे बहुव्रीहौ इत्यस्य सूत्रस्य कः अर्थः स्यात् दिग्वाचनां दिक्समासे किं भवति दिग्वाचनां यः बहुव्रीहि समासः तत्र सर्वादीनां सर्वनामसंज्ञा न भवति इत्यर्थः स्यात् खलु दिक्समासे बहुव्रीहौ सर्वादीनि विभाषा सर्वनामसंज्ञानि भवन्ति इति सूत्रार्थः तत्र विभाषा पदस्य कः अर्थः नवा नवा नाम निषेधः दिक्समासे बहुव्रीहौ दिक्समासे सर्वादीनि न सर्वनामसंज्ञानि भवन्ति इति उच्यते यदि विभाषादिक्समासे बहुव्रीहौ इत्यनेनापि निषेधः एव क्रियते तर्हि तस्य अनन्तरं न बहुव्रीहौ इति पुनः निषेधवचनं किमर्थम् अथवा न बहुव्रीहौ इत्यनेनैव निषेधे कृते पुनः विभाषादिक्समासे इति वक्तव्यं किमर्थमस्ति यदि तेनेपि विभाषादिक्समासे बहुव्रीहौ इति
सूत्रेणापि पुनः निषेधः एव क्रियते चेत् तर्हि स निषेधः न बहुब्रीहौ इत्यनेन कृतः अस्ति खलु। आम् न बहुब्रीहौ इत्यत्र निषेधः कृतत्वात् निषेधस्य कृतत्वात् दिक्समासे बहुब्रीहौ पुनः निषेधः भवति नवा भवति। नवा इत्युक्ते विभाषा। नवा इत्यस्य कः अर्थः? निषेधः। निषेधस्य विभाषा इति संज्ञा भवति चेत् दिक्समासे बहुब्रीहौ सर्वादीनि सर्वनामसंज्ञानि न भवन्ति इति सूत्रार्थः स्यात् विभाषा इत्यस्य। तत्तु सिद्ध एव खलु स निषेधः। स निषेधः न बहुब्रीहौ इत्यनेनैव सिद्धः अस्ति। पुनः किमर्थं विधानं? तत्र पुनः प्रतिषेध उपादानम् अनर्थकं स्यात् खलु। अतः नवा इति यदि निषेधार्थकः तर्हि एतत् सूत्रं व्यर्थं भवति। अस्य सूत्रस्य संरचनमेव व्यर्थं भवति। विभाषादिक्समासे बहुब्रीहौ इति सूत्रस्य सूत्रकरणमेव व्यर्थं जायते। एवं स्थिते नवा इत्यस्य कः अर्थः ग्राह्यः तर्हि इति चेत् समुदायरूपः एव ग्राह्यः। तस्मात् निपातसमुदायो अयम् इति दर्शयन्नाह नेति प्रतिषेध इत्यादि। सूत्रकारः वृत्तिकारः कथं प्रदर्शयति सूत्रार्थं? न इति प्रतिषेधः वा इति विकल्पः इति शास्त्रम्। सूत्रकारस्य वृत्तिं कथं दर्शयति वृत्तिकारः? न इति प्रतिषेधः वा इति विभाषा अथवा विकल्पः। निषेधविकल्पयोः विभाषा इति संज्ञा भवति इति सूत्रार्थं दर्शयति वृत्तिकारः। न तु नवा इति प्रतिषेधः प्रतिषेधस्य विभाषा इति संज्ञा भवति इति न वदति सूत्रार्थम्। एवं च नवा इति एकोपि निपातः अस्ति, एकरूपः निपातः अपि अस्ति, परन्तु तस्य ग्रहणं नास्ति। किमर्थं? विभाषादिक्समासे बहुब्रीहौ इत्यत्र न बहुब्रीहौ इत्यनेनैव सिद्धत्वात् निषेधस्य पुनः विभाषावचनं ज्ञापयति यत् अत्र नवा इति शब्दस्य निषेधार्थकस्य ग्रहणं नास्ति विभाषा इत्यत्र, अपि तु पक्षे भवनरूपस्य वा भवति इत्यस्यैव ग्रहणं। न इति वा इति अत्र निपातसमुदायः वर्तते, न तु एको निपातः। अवगतं वा? आम्। इदानीं विभाषा इत्युच्यते। कति विधाः सन्ति? प्राप्तविभाषा, अप्राप्तविभाषा, उभयत्र विभाषा। उभयत्र। व्यवस्थितविभाषा इत्यपि अस्ति। व्यवस्थितविभाषा इत्यपि अस्ति। मया विस्मृतः तद् लेखनं। व्यवस्थितविभाषा इत्यपि अस्ति। प्राप्तविभाषा अप्राप्तविभाषा उभयत्र विभाषा इति तु प्रसिद्धः। प्राप्ता अप्राप्ता उभयत्र इति। एवं विभाषा त्रिप्रकाराः इत्युक्तं। वस्तुतः प्रकारचतुष्टयं वर्तते। व्यवस्थितविभाषा इत्यपि इत्यस्य योजनेन प्रकारचतुष्टयं विभाषा इत्यस्य। तत्र प्राप्तविभाषा कथं भवति? उदाहरणं विभाषोपपदेन प्रतीयमाने। विभाषा उपपदेन प्रतीयमाने इति सूत्रं। तत्र स्वरितञ्तः कृतभिप्राये क्रियाफले इत्यनेन सूत्रेण आत्मनेपदं प्राप्तमासीत्। तत्र यदि उपपदेन प्रतीयमानं भवति चेत् तत्र स्वरितञ्तः कृतभिप्राये क्रियाफले इत्यस्य कः अर्थः? यदि क्रियायाः फलं कर्तृगामि भवति चेत् तदा आत्मनेपदं भवति। उदाहरणार्थं प्रसिद्धम् उदाहरणं पचति पचते। यदि पाकः स्वस्य कृते करोति पक्ता तदा पचते। अन्येभ्यः करोति चेत् तर्हि पचति।
तत्र यदि आत्मनेपदेन कस्य भानं भवति? आत्मनेपदप्रयोगे पचते इत्यत्र आत्मनेपदं किं द्योतयति? अत्र क्रियायाः फलम् आत्मगामी अस्ति इति खलु? आम्। परस्मैपदं यदि पश्यामः, परस्मैपदस्य श्रवणं किं ज्ञापयति, किं द्योतयति इति चेत् क्रियायाः फलं परगामी अस्ति इति। एतदेव अयमेव अर्थः यदि उपपदेन प्रतीयते चेत्, समीपोच्चारितेन पदेन यदा अयमर्थः प्रतीयमानः भवति चेत् तर्हि किं भवति? तत्र विकल्पेन आत्मनेपदं भवति। विकल्पेन कदा भवति महोदय? उदाहरणार्थं स्वस्य कृते पचति इति वक्तुं शक्यते। स्वस्य कृते पचते इति वक्तव्यं वा, स्वस्य कृते पचति इति वक्तव्यं वा? एतद् उभयं सिद्ध्यति। कथम्? अयमर्थः समीपोच्चारितेन पदेन ज्ञातः स्वस्य कृते इति खलु? यदि वाक्यम् एवमस्ति, देवदत्तः पचति, इदानीम् अर्थः कः? देवदत्तः अन्येभ्यः पाकं करोति इत्यर्थः। देवदत्तः पचते इत्यस्य कः अर्थः? स्वस्य कृते पाकं करोति इत्यर्थः। इदानीं देवदत्तः स्वस्य कृते इति एतत् सर्वं वाक्ये एव अस्ति। तदा पचति इति प्रयोक्तव्यं वा, पचते इति प्रयोक्तव्यं वा, आत्मनेपदं वा परस्मैपदं वा चेत् उभयं। विभाषा उपपदेन प्रतीयमाने, उपपदेन सह यदा तस्य अर्थस्य प्रतीतिर्भवति तदा विकल्पेन आत्मनेपदं भवति। अवगतं वा? एवं तत्र पश्यामश्चेत् विभाषा उपपदेन प्रतीयमाने इत्यत्र केभ्यः भवति आत्मनेपदविकल्पः इति चेत् स्वरितञ्यतः, स्वरितेत् धातुभ्यः इञित् धातुभ्यः भवति आत्मनेपदं। तत्तु पूर्वस्मादेव सूत्रात् प्राप्तं खलु आत्मनेपदं स्वरितञ्यतः कृतभिप्राये क्रियाफले इति। भाषोपपदेन प्रतीयमाने इति यद् आत्मनेपदं विधीयते इत्यनेन विकल्पेन आत्मनेपदविधानं, तत्तु स्वरितञ्यतः कृतभिप्राय इत्यनेन नित्यम् आत्मनेपदे प्राप्ते विधीयते खलु। तत्र आत्मनेपदस्य प्राप्तिरासीत् पूर्वस्मादेव सूत्रात्, पुनः विकल्पं शास्ति, अतः प्राप्ते इयं विभाषा। अवगतं वा? इदानीं विभाषापदेन किं किं भवति? भाव अभावांशो विभाषापदवाच्यौ भवति न भवति। भाव अंड अभाव, भावश्च अभावश्च, एतो अंशो विभाषापदवाच्यौ भवतः। एवं च अत्र भवति इति अंशः स्वरितञ्यतः इत्यनेनैव प्राप्तः आसीत् खलु। आत्मनेपदं भवति इति भवति इति अंशः स्वरितञ्यतः इत्यनेन प्राप्तः आसीत्। विभाषापदम् उपयुज्यमानम् इदानीं किं करोति? अभावांशं द्योतयति। अत्र न भवति इति अंशं द्योतयति। प्राप्तविभाषास्थलेषु भावांशस्य सत्वात् अभावांशः विभाषापदेन विधीयते। अवगतं वा? यदा उपपदेन प्रतीतिर्भवति, क्रियायाः फलं कर्तृगामी अस्ति वा परगामी अस्ति वा इति एतत् यदि उपपदेन प्रतीयमानं भवति तदा विभाषा आत्मनेपदं भवति। इत्युक्ते यत् आत्मनेपदं पूर्वस्मादेव सूत्रात् प्राप्तमासीत् तस्य पक्षे अभावः इति ज्ञापयति। भवति इत्यंशः तावत् अस्ति सिद्धः। आत्मनेपदं भवति इति अंशः तावत् सिद्धः अस्ति। प्राप्तविभाषास्थलेषु भावांशः अस्ति सिद्धः। भावांशस्य सत्वात् अभावांशः विभाषापदेन विधीयते। न भवति इत्यंशः भवति प्राप्तविभाषास्थलेषु। अवगतं वा? आम्।
अप्राप्तविभाषास्थलेषु कथमस्ति? अत्र अभावांशः केन सूत्रेण विधीयते महोदय? विभाषापदेन। विभाषापदस्य द्वौ अर्थौ आम्, भवति अत्र न भवति। प्राप्तविभाषायां स्वरितनितकर्तृभिप्राये क्रियाफले इति सूत्रात् आत्मनेपदं तु विधीयते। सत्यं। तत्तु प्राप्तं। प्राप्तस्य विकल्पनं। विकल्पनं केन सूत्रेण? विभाषा उपपदेन प्रतीयमाने इति सूत्रेण। तत् सूत्रं वा? तत् सूत्रं। विभाषोपपदेन प्रतीयमाने शेषात् कर्तरि परस्मैपदम् अनुपराभ्यां क्रियः इति तत् सूत्रम्। विभाषोपपदेन प्रतीयमाने इति सूत्रं वर्तते। इदानीम् अत्र विभाषा भवति, आत्मनेपदं विभाषा भवति इत्युक्तौ किं भवति? कः अर्थः उपस्थापितः भवति? भवति इति अंशस्तावत् स्वरितनितः इत्यनेनैव सिद्धः अस्ति। न भवति इति अंशः अस्ति खलु विभाषापदस्य, सः अर्थः अत्र उपस्थितो भवति, विभाषापदेन उपस्थापितः भवति। पक्षे न भवति। स्वरितनितः कर्तृभिप्रायक्रियाफले इति सूत्रेण आत्मनेपदं भवति, विभाषोपपदेन प्रतीयमाने पक्षे न भवति। अवगतं वा? अप्राप्तविभाषास्थलेषु कथं भवति? विभाषा दिक्समासे बहुव्रीहौ इति सूत्रं वर्तते। तत्र विभाषा इति पदम् उपयुक्तं वर्तते। अत्र विभाषा कीदृशी अस्ति इति चेत् न बहुव्रीहौ इत्यनेन सर्वनामसंज्ञायाः बहुव्रीहौ समासे नित्यं प्रतिषेधे प्राप्ते विभाषा संज्ञा विधीयते खलु। बहुव्रीहौ समासे सर्वादीनि सर्वनामसंज्ञानि न भवन्ति इत्युक्तम्। प्रियसर्वाय इत्येव भवति, न तु प्रियसर्वस्मै इत्युक्तमस्ति। प्रियसर्वस्मै इति भवति वा प्रियसर्वाय इति भवति वा? सर्वशब्दस्य चतुर्थी विभक्तौ किं रूपं? सर्वस्मै खलु। सर्वशब्दस्य चतुर्थी विभक्तौ सर्वस्मै इति रूपं। स एव सर्वशब्दः यदा बहुव्रीहौ समासे प्रियसर्वः इति अस्ति तदा तत्र सर्वादीनां सर्वनामसंज्ञा भवति वा? न। प्रियः सर्वः यस्य सः प्रियसर्वः, तस्मै प्रियसर्वस्मै इति भवति वा अथवा प्रियसर्वाय इति भवति वा? प्रियसर्वाय इति भवति। किमर्थं? न बहुव्रीहौ। बहुव्रीहौ समासे सर्वादीनि सर्वनामसंज्ञानि न भवन्ति इत्युक्तं खलु। इत्युक्ते बहुव्रीहौ समासे सर्वादीनां सर्वनामसंज्ञा नास्ति। इदानीं बहुव्रीहौ समासे तदपि यदि दिग्वाचनां समासः भवति तदा विभाषा सर्वनामसंज्ञा भवति इति उच्यते। इदानीं निषेधस्य प्राप्तिः, निषेधः नित्यः आसीत् इत्युक्ते सर्वनामसंज्ञा आसीत् वा बहुव्रीहौ समासे? नासीत्। सर्वनामसंज्ञायाः अभावे सर्वनामसंज्ञा विभाषा भवति इत्यस्य कः अर्थः भवति? भवति इत्यंशस्य तत्र उपस्थानं भवति खलु। भावांशस्य तत्र उपस्थितिर्भवति विभाषापदेन। भावाभावांशौ विभाषापदवाच्यौ। अत्र अप्राप्तविभाषास्थलेषु अभावांशस्य सत्वात् बहुव्रीहौ समासे सर्वादीनि न सर्वनामसंज्ञानि इति अस्ति खलु। दिक्समासे बहुव्रीहौ विभाषा भवति इत्युक्ते अभावांशस्य सत्वात् भावांशः विभाषापदेन विधीयते। पक्षे भवति। दिक्समासे बहुव्रीहौ सर्वादीनि सर्वनामसंज्ञानि पक्षे भवन्ति। न भवति इत्युक्तम्। इदानीं भवति इति अर्थः विभाषापदेन उपस्थापितो भवति। नाम प्रथमं निषेधं क्रियते, तत्पश्चात् तस्य विभाषा इत्यनेन एवं पुरस्तादपवादः इत्युक्तम्। अप्राप्तविभाषेयम् इति व्याख्यानमपि कृतं तथैव खलु, स्मर्यते वा? प्रायेण तत्र
न बहुव्रीहौ इति सूत्रम् अनन्तरम् अस्ति, विभाषादिक्समासे बहुव्रीहौ इति सूत्रं तस्मात् आदौ अस्ति। पुरस्तादेव वर्तते। आदौ बहुव्रीहौ विभाषादिक्समासे बहुव्रीहौ, तदनन्तरं न बहुव्रीहौ क्रमः सूत्रकारस्य। अग्रे निषेधसूत्रम् अस्ति इति कारणेन पुरस्तात् तस्य विकल्पनं करोति। एवं च निषेधस्य प्राप्तिः अस्ति इति कारणेन संज्ञायाः निषेधः आसीत्। संज्ञानिषेधे प्राप्ते विकल्पनं किं शास्ति? संज्ञापक्षे भवति इति भावांशं शास्ति। पक्षे भवति दिक्समासे बहुव्रीहौ सर्वादीनि वा सर्वनामसंज्ञानि भवन्ति इति उच्यते। अवगतं वा? अप्राप्तविभाषा एव अस्ति। उभयत्र विभाषा इति तृतीया। उभयत्र विभाषा इत्यपि उच्यते शास्त्रे, क्वचित् प्राप्ताप्राप्तविभाषा इत्यपि उच्यते। तस्यैव अपरं नाम प्राप्ताप्राप्तविभाषा अथवा उभयत्र विभाषा। उभयत्र विभाषास्तरेषु कथं भवति? यदा प्राप्त अप्राप्तयोः विकल्पः विधीयते स उभयत्र विभाषा इति गण्यते। प्राप्ते अपि विभाषा, अप्राप्ते अपि विभाषा। एवं कुत्र अस्ति पश्यामः। विभाषाश्वेः इति इत्यत्र कित्सु प्राप्ते पित्सु अप्राप्ते विकल्पः विधीयमानः आदौ नेति प्रतिषेधेन समीकृते पश्चात् विकल्पः प्रवर्तते। विभाषाश्वेः इति एकं सूत्रं वर्तते। अष्टाध्यायीं पश्यन्तु कृपया। अष्टाध्यायी मध्ये तत्र षष्ठाध्यायस्य प्रथमपादस्य इदं सूत्रम्। विंशतेः प्राक् स्यात् इदं सूत्रं, बिफोर् 20। अस्ति वा तत्रैव विभाषाश्वेः? लब्धं वा? ओ एकं निमिषं, किञ्चित् अग्रे अपि गतं स्यात्। 30th विभाषाश्वेः। ओ अस्तु अस्तु अस्तु, विभाषाश्वेः 30। विभाषाश्वेः लब्धं वा? तत्र तस्मात् पूर्वतनं सूत्रं लिड्यङोश्च इति सूत्रं वर्तते। लिट्लकारे यङ् प्रत्यये च परे श्वयतेः नाम श्वि इति धातोः विकल्पेन सम्प्रसारणं भवति इति सूत्रार्थः। तत्र शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रमेकं वर्तते। प्रायेण 13तमं वा 14तमं वा स्यात्, 13-14। षडः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे। शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यस्मात् सूत्रात् सम्प्रसारणम् इति अनुवर्तते। तत् अत्र अन्वयं प्राप्नोति। लिड् यङोः सप्तमी विभक्तिः। लिटि परतः यङ् प्रत्यये च परतः किं भवति? श्वेः इत्युक्ते श्वि इति धातोः सम्प्रसारणं भवति इति सूत्रार्थः। कथं भवति? विकल्पेन भवति। इदानीम् एकं सूत्रं शङः सम्प्रसारणम् इत्यस्य अनन्तरम् एकं सूत्रं वर्तते। किं तत्? यजादीनां किति इति सूत्रमेकं वर्तते। स्वपि यजादीनां किति इति। तत्र यजादीनां किति, यजादिगणपठितानां धातूनां कित् प्रत्यये परे सम्प्रसारणं भवति इति सूत्रार्थः। वच् स्वप् यज्। वच् वच् धातोः स्वप धातोः यजादीनां धातूनां, यजादि इति गणः, यजादीनां धातूनां किं भवति? सम्प्रसारणं भवति। कदा भवति? किति प्रत्यये परतः भवति इति। लिट्लकारे अपि कित्वं वर्तते। तत् कथम् इति पश्यामः। तत् अग्रे गत्वा पुनः सिंहावलोकनं कुर्मः।
उदाहरणानि उदाहरणे पश्यामश्चेत् तत्र एतद् अवगतं भवति, उभयतरपि भाषा इति अवगतं भवति। उदाहरणं किं? शुशाव शुशुवतुः शुशुवुः, शिश्वाय शिश्वीयतुः शिश्वीयुः, अथवा शुशाव शिश्वाय शुशुवतुः शिश्वीयतुः शुशुवुः शिश्वीयुः। शुशाव शिश्वाय शुशुवतुः शिश्वीयतुः शुशुवुः शिश्वीयुः इति। किं किं जायते अत्र? इदं तु प्रसिद्धं, सर्वे अवगच्छन्ति। चित्तस्थि सिप्तस्थ मिब्बस्मस् इति। लिट्लकारे तेषां स्थाने किं किं भवति? नलतु नल् अतुस् उस् थल् नल् व म इति आदेशाः भवन्ति खलु। तस्य असंयोगाल् लिट्कित् इति कित्वमपि भवति। केषां? नल् अतुस् उस् थल् अथुस् अ नल् व म इति एतेषां मध्ये कित् इति कित्वं शास्ति। असंयोगाल् लिट्कित् इति कस्य कस्य कित्वं भवति? असंयोगात् लिट्कित्। असंयोगात् असंयोगान्तात् धातोः उत्तरस्य अपित् लिट् कित् भवति इति उच्यते। सार्वधातुकम् अपित् असंयोगात् लिट् कित् इति अयं क्रमः। अष्टाध्यायी वर्तते खलु। आम्। तत्र प्रथमाध्यायस्य द्वितीयपादम् एकवारं पश्यन्तु। 1-2 प्रथमाध्यायस्य द्वितीयपादम्। द्वितीयपादे आदौ एव वर्तते असंयोगात् लिट् कित्। असंयोगात् लिट् कित्। तस्मात् पुरस्तात् किं सूत्रं वर्तते? तस्योपरि किं सूत्रं वर्तते? सार्वधातुकम् अपित्। सार्वधातुकम् अपित्। तस्मात् सूत्रात् अपित् इति अनुवर्तते। असंयोगात् असंयोगात् इत्यत्र पंचमी विभक्ति। संयोगान्तात् असंयोगात् परस्य अपित् लिट्। अपित् इति विशेषणं लिट् इत्यस्य। अपित् लिट् किं भवति? कित् भवति, किद्वत् भवति इत्यर्थः। अत्र पित् किमस्ति? तिप् सिप् मिप् एतत् एते त्रयः प्रत्ययाः पित् प्रत्ययाः खलु। तस्य स्थाने विधीयमानाः आदेशाः नल् थल् नल् एतेपि पित्। अत्र तस् झि थस् थ वस् मस् एते अपित् प्रत्ययाः। तस्य स्थाने विधीयमानाः अतुस् उस् अथुस् अ व म एते सर्वे अपि अपित् प्रत्ययाः खलु। इदानीम् अपित् लिट् वक्तुं शक्यते वा एतेषाम्? एते अपित् लिट् किं भवन्ति? किद् भवन्ति। अतः एतानि किद्वचनानि, एतानि पिद्वचनानि। नल् थल् नल् इति पिद्वचनानि। अथुस् अतुस् उस् अथुस् अ व म इति एतानि किद्वचनानि। वक्तुं शक्यते वा एवम्? कित् इति विधानं सार्वधातुकम् अपित् इत्यस्य अपवादं भवति वा? अप्राप्तमस्ति। कुतः इति चेत् लिट्लकारः आर्धधातुकसंज्ञकः अस्ति। लिट्लकारः आर्धधातुकसंज्ञकः, अतः सार्वधातुकमपित् इति अस्य सूत्रस्य सार्वधातुकमपित् इति सूत्रस्य सञ्चारः लिट्लकारेण प्रवर्तते। अतः एतद् पुनः वक्तव्यं भवति सूत्रकारस्य। असंयोगात् लिट् कित् इति पुनः किमर्थं वदति इति चेत् सार्वधातुकम् अपित् इति सूत्रेण सञ्चार नाम कार्यं न भवति। कुतः? लिट्लकारः आर्धधातुकसंज्ञकः। एवम्। इदानीं वचिस्वपि यजादीनां किति यजादिगणपठितानां धातूनां कित् प्रत्यये परे सम्प्रसारणं भवति इत्युक्ते एते कित् प्रत्ययाः सन्ति वा? आम्। एतेषु परतः सम्प्रसारणं भवेत् खलु। टुवोश्वि इति धातुः अयं कुत्र पठितः? यजादिगणे पठितः। तस्मात् धातोः लिट्लकारं यदि लिट्लकारस्य प्रयोगं कुर्मः तदा प्रथमपुरुषः श्वी प्लस् नल्, श्वी अथुस् अतुस् श्वी उस् एवमस्ति क्रमः खलु।
पित्वचनानि एतानि, किद्वचनानि एतानि। सत्यम्। इदानीं वचिस्वपि यजादीनां किति इति सूत्रं वर्तते। किं शास्ति? वचिस्वपि यजादीनां किति परतः सम्प्रसारणं भवति इति। इदानीं कित् प्रत्ययेषु परतः अस्य श्वी इत्यस्य सम्प्रसारणं प्राप्नोति खलु? कुत्र प्राप्तिरस्ति? किद्वचनेषु प्राप्तिरस्ति। वचिस्वपि यजादीनां किति इति सूत्रं किद्वचनेषु सम्प्रसारणं शास्ति। अतः कित्सु सम्प्रसारणम् अस्ति, पित्सु सम्प्रसारणं नास्ति। अस्ति वा एवं क्रमः? किद्वचनेषु सम्प्रसारणं नास्ति, किद्वचनेषु सम्प्रसारणम् अस्ति। अवगतं वा? वचिस्वपि यजादीनां किति इति सूत्रेण। नाम इत्युक्ते श्वी इत्यस्य धातोः क्वचित् सम्प्रसारणम् अस्ति, क्वचित् सम्प्रसारणम् अस्ति, क्वचित् सम्प्रसारणं नास्ति। किद्वचनेषु अस्ति, पिद्वचनेषु नास्ति। इदानीं विभाषाश्वेः इति सूत्रं तत् पुनः पश्यन्तु। षष्ठाध्यायस्य प्रथमपादस्य सूत्रं 30तमं सूत्रं विभाषाश्वेः। किं शास्ति? श्वयतेः सम्प्रसारणं विभाषा भवति कदा? लिटि। वचिस्वपि यजादीनां किति इत्यनेन किति सम्प्रसारणं प्राप्तम्, अकिति अप्राप्तं खलु? पिद्वचनेषु नल् थल् नल् इति एतेषु सम्प्रसारणं न प्राप्तं, द्विवचनेषु बहुवचनेषु च प्राप्तं सम्प्रसारणम्। एवं वा? विभाषाश्वेः इति यदि प्राप्तविभाषा इति मन्यामहे, विभाषाश्वेः एवं वचिस्वपि यजादीनां किति इति सम्प्रसारणे प्राप्ते विभाषाश्वेः। किं शास्ति इदानीं? यत् कित्सु सम्प्रसारणविधानम् अस्ति तत् लिट्लकारे विकल्पेन भवति इति वदति। इत्युक्ते विभाषाश्वेः इति यदि प्राप्तविभाषा तदा कित्सु विकल्पेन सम्प्रसारणं स्यात्, कित्सु न किमपि स्यात् खलु? एवं वा? यदि अप्राप्तविभाषा इयम् इति मन्यामहे, वचिस्वपि यजादीनां किति इति कित्सु एव सम्प्रसारणं प्राप्तमासीत्, इदानीं विभाषाश्वेः। किमर्थमिदं सूत्रं? यत्र सम्प्रसारणं नास्ति तत्रापि सम्प्रसारणं विकल्पेन भवतु इति। तदा यदि अप्राप्तविभाषा स्यात् तदा पित्सु विकल्पः स्यात्। नल् थल् नल् इत्यादिषु विकल्पेन सम्प्रसारणं भवति। कित्सु वचिस्वपि यजादीनां किति इति नित्यं सम्प्रसारणं प्राप्नोति। अवगतं वा? अवगतं वा? परन्तु अयं प्राप्तविभाषापि नेष्यते, अप्राप्तविभाषापि नेष्यते। यत्र इत्युक्ते पित्सु अपि विकल्पः इष्यते, कित्सु अपि विकल्पः इष्यते। यदि इयं प्राप्तविभाषा तदा कित्सु विकल्पः, पित्सु किमपि एकमेव रूपं। पित्सु सम्प्रसारणं न भवति, तत्र असम्प्रसारणं रूपं पित्सु। नल् थल् नल् इत्यादिषु एकवचनेषु। द्विवचन बहुवचनेषु विकल्पेन सम्प्रसारणरूपं यदि प्राप्तविभाषा। यदि अप्राप्तविभाषा तदा एकवचनेषु सम्प्रसारणरूपम् असम्प्रसारणरूपम् इति रूपद्वयम्। सम्प्रसारणपक्षः असम्प्रसारणपक्षः इति रूपद्वयम्। किद्वचनेषु नाम द्विवचनेषु बहुवचनेषु च तत्र नित्यं सम्प्रसारणं वचिस्वपि यजादीनां किति इति सूत्रेण। एवं वा? इदानीं नवा इति विभाषा, तत्र विभाषाश्वेः इति उक्तं खलु? विभाषाश्वेः इति उक्तं। विभाषा नाम का? इयं विभाषा नाम निषेधविकल्पयोः विभाषा संज्ञा भवति। इत्युक्ते आदौ निषेधः प्रवर्तते। यत्र यत्र विभाषा भवति तत्र तत्र कथं सूत्रं प्रवर्तते इति चेत् आदौ निषेधः प्रवर्तते।
निषेधः कुत्र विधीयमानस्य खलु निषेधः भवति आम् यद् विधीयते तस्य निषेधः भवति किं विधीयते पूर्वं श्वी इति धातोः सम्प्रसारणविधानं कस्मात् सूत्रात् कृतमासीत् पूर्वं वचिस्वपि यजादीनां इति तत्र विधीयमानस्य सम्प्रसारणस्य आदौ निषेधः भवति न इत्युक्ते कित्सु सम्प्रसारणं नास्ति इति आदौ एवं वा इदानीं पिद्वचनेषु नाम एकवचनेषु सम्प्रसारणं प्राप्तमेव नासीत् द्विवचन बहुवचनेषु यत् प्राप्तमासीत् सम्प्रसारणं तस्य आदौ निषेधः क्रियते इदानीं निषेधः क्रियते इदानीं पिद्वचनेषु अपि सम्प्रसारणं नास्ति किद्वचनेषु अपि सम्प्रसारणं नास्ति एवं च सम्प्रसारणनिमित्त अनिमित्तभेदात् विषयभेदः यः आसीत् तं समीकरोति न इति एवं वा पश्यामः उदाहरणम् इतोपि स्फुटं भवति तत्र कोष्टकं दत्तमस्ति सर्वस्याः सम्प्रसारणनिमित्ततायाः तुल्यताम् आपादयति तदनन्तरं किं भवति तस्मिन् समीकृते पिति च वा इति अस्ति पिति च किति च प्रवर्तमानः विकल्पः विधिमुखेन सर्वत्र पाक्षिकं कार्यं सम्पादयति सम्प्रसारणं पक्षे भवति इति इदानीं विभाषाश्वेः इति प्राप्तविभाषा पुनः तत् कोष्टकरूपेण प्रदर्शितं भवति प्राप्तविभाषा यदि भवति तर्हि कुत्र सम्प्रसारणं भवति प्राप्तस्य सम्प्रसारणस्य विकल्पनं शास्ति कुत्र प्राप्तमासीत् किति किति खलु किद्वचनेषु प्राप्तमासीत् अत्र सम्प्रसारणविकल्पः भवति प्राप्तस्य विकल्पनम् इत्युक्ते श्वी अतुस् इति क्वचित् शु अतुस् इति क्वचित् सम्प्रसारणे कृते शु इति रूपम् अत्र विकल्पः भवति एकवचनेषु पिद्वचनेषु एकमेव रूपम् अत्र सम्प्रसारणं नास्ति इति यदि प्राप्तविभाषा यदि अप्राप्तविभाषा मन्यामहे तदा किं भवति अत्र विकल्पनं भवति यत्र प्राप्तं नासीत् यत्र सम्प्रसारणस्य प्राप्तिर्नासीत् एकवचनेषु तत्र विकल्पः भवति यत्र प्राप्तम् आसीत् कुत्र किद्वचनेषु प्राप्तम् आसीत् द्विवचन बहुवचनेषु प्राप्तम् आसीत् तत्र किमपि न करोति अप्राप्तस्थले विभाषां शास्ति अप्राप्तं किम् अप्राप्तं कुत्र आसीत् सम्प्रसारणम् इति चेत् एकवचनेषु अप्राप्तम् आसीत् तत्र सम्प्रसारणविधानं विकल्पेन विधानं शास्ति एवं कृत्वा प्राप्तविभाषायामपि दोषः अप्राप्तविभाषायामपि दोषः उभयत्र विभाषा इति मन्यामहे तदा किं भवति विभाषाश्वेः इति उभयत्र विभाषा इदानीम् आदौ न इति अर्थः उपस्थितो भवति विभाषा इति अस्ति खलु अत्र विभाषाश्वेः विभाषा इति कस्य अर्थः अथवा कस्य संज्ञा इति चेत् निषेधविकल्पयोः विभाषा संज्ञा इति कृतम् निषेधविकल्पयोः विभाषा इति संज्ञा कृता वर्तते खलु इत्युक्ते आदौ निषेधः प्रवर्तते यत्र यत्र विभाषा इति पदम् उपयुज्यते तत्र आदौ निषेधः प्रवर्तते इत्युक्ते सम्प्रसारणं न भवति सम्प्रसारणं कुत्र न भवति अत्र प्राप्तमासीत् किद्वचनेषु द्विवचन बहुवचनेषु प्राप्तमासीत् तदिदानीं न भवति अत्र सम्प्रसारणस्य निमित्तं किम् आसीत् कित् खलु कित् प्रत्यये परे सम्प्रसारणं भवति एतानि किद्वचनानि निमित्तभूतानि आसन् एतानि पिद्वचनानि अनिमित्तानि आसन् खलु सम्प्रसारणस्य निमित्तानि अनिमित्तानि इदानीं समीकृतानि एतानि निमित्तानि आसन् पिद्वचनानि एतानि किद्वचनानि निमित्तानि आसन् एतानि पिद्वचनानि अनिमित्तानि आसन् इदानीं निमित्त अनिमित्त इति एतदुभयं समीकृतं भवति न इति निषेधेन अत्रापि प्राप्तिर्नासीत् इदानीम् अत्र निषेधः कृतः इति कृत्वा समीकृतं भवति दे आल् स्टैण्ड् इक्वल् कुत्रापि निषेधः कुत्रापि सम्प्रसारणस्य प्राप्तिर्नास्ति तदनन्तरं विभाषा इत्यस्य कः अर्थः निषेधः अनन्तरं
विकल्पः खलु। सेकेंड स्टेप किं भवति विभाषायाः इति चेत् वा संप्रसारणं विकल्पेन संप्रसारणं भवति इति। श्वयतेः विकल्पेन संप्रसारणं भवति। श्वयतेः आदौ निषेधः, श्वी धातोः आदौ निषेधः भवति लिट्लकारे परतः। इत्युक्ते संप्रसारणं येषु प्रत्ययेषु परतः प्राप्तमासीत् तत् निषिध्यते। इत्युक्ते द्विवचन बहुवचनेषु निषेधः कृतः, तेन किद्वचनम् अकिद्वचनम् इति सर्वं समानम् अस्ति, कुत्रापि संप्रसारणस्य प्राप्तिर्नास्ति। तदनन्तरं विभाषा इति पदं किं शास्ति? विकल्पं शास्ति। आदौ निषेधं शास्ति, अनन्तरं विकल्पं शास्ति। न इति वा इति। न इति वा इति आदौ निषेधं कृत्वा अनन्तरं विकल्पं शास्ति। सो इदानीं विकल्पः कुत्र भवति? निषेधः कृतः इति कारणेन सर्वे अपि प्रत्ययाः नल् अतुस् उस् थल् अतुस् अ नल् व म इति एते सर्वेपि प्रत्ययाः कीदृशाः सन्ति? इदानीम् अनिमित्ताः सन्ति खलु। निमित्त अनिमित्त भेदवर्जिताः सन्ति। सर्वे अपि अत्र अनिमित्ताः सन्ति खलु संप्रसारणविधाने। इदानीं सर्वेषां निमित्ततां शास्ति। वा संप्रसारणं भवति लिट् लकारे परतः नल् अतुस् उस् थल् अतुस् अ नल् व म इति एतत् सर्वं लिडादेशाः। तस्मिन् लिडादेशे परे श्वयतेः विकल्पेन संप्रसारणं भवति इत्यर्थः। श्वी इत्यस्य नल् प्रत्यये परे संप्रसारण विकल्पः भवति। अतः श्वी प्लस नल् इत्यपि सिद्ध्यति, शु इत्यपि भवति संप्रसारणे कृते। अवगतं वा? आम्। पुनः तत्र गच्छामः। कुत्र? एतत् सर्वम् अवगतं वा? नवा इति निषेधविकल्पयोः विभाषा संज्ञायां नवेति विभाषा इत्यत्र निषेधस्यापि विभाषा संज्ञा विकल्पस्यापि विभाषा संज्ञा कृता खलु। निषेधविकल्पयोः विभाषा संज्ञायाम् आदौ निषेधः प्रवर्तमानः। आदौ किं भवति? विभाषाश्वेः इत्यत्र आदौ निषेधः प्रवर्तते। विभाषा इति पदेन आदौ निषेधः प्रवर्तते। निषेधः किं करोति? संप्रसारणस्य यत्र प्राप्तिर्वर्तते तत्र निषेधं शास्ति। संप्रसारणस्य प्राप्तिः कुत्र वर्तते? द्विवचन बहुवचनेषु वर्तते खलु। किद्वचनेषु वर्तते संप्रसारण प्राप्तिः, तत्र आदौ निषेधः भवति। एवं निषेधे कृते आदौ निषेधः प्रवर्तमानः किं साधयति इति चेत् संप्रसारण निमित्त अनिमित्त भेदात् यः विषयभेदः आसीत् तं समीकरोति खलु। संप्रसारणस्य निमित्तानि एतानि वचनानि द्विवचन बहुवचनानि संप्रसारणस्य निमित्तानि, एकवचनानि संप्रसारणस्य अनिमित्तानि इति कृत्वा अयं भेदः विषयभेदः आसीत् खलु। सत्यं। वचिस्वपि यजादीनां किति इति संप्रसारणस्य या प्राप्तिः आसीत् तत्र विषयभेदः कृतः आसीत्। किद्वचनेषु संप्रसारणं भवति, अकिद्वचनेषु संप्रसारणं न भवति इति। इत्युक्ते संप्रसारणस्य निमित्तं कित्, संप्रसारणस्य अनिमित्तं कित्, अपित्, अकित् इति क्षम्यतां। संप्रसारणस्य निमित्तं कित्, संप्रसारणस्य अनिमित्तं पित् इति। एवं वा? एकवचनं संप्रसारणस्य अनिमित्तं, द्विवचन बहुवचने संप्रसारणस्य निमित्ते। एवं विषयभेदः कृतः आसीत्। तं विषयभेदं न इति निषेधेन किं भवति? इदानीं समीकृतं भवति। आदौ विभाषा इति पदं कमर्थम् उपस्थापयति इति चेत् निषेधार्थम् उपस्थापयति। न भवति
न भवति इति कृत्वा किं कृतं भवति? यत्र सम्प्रसारणस्य प्राप्तिरासीत् तं सर्वं निषेधेन समीकरोति। कुत्रापि सम्प्रसारणं नास्ति, इदानीं सर्वे समानाः, सर्वेपि प्रत्ययाः समानाः, सम्प्रसारणस्य अनिमित्ताः इति। तदनन्तरं सर्वस्याः श्वेः सम्प्रसारणं भवति लिटि परतः। सर्वस्याः सम्प्रसारणनिमित्ततया तुल्यताम् आपादयति। अवगतं वा? आं महोदय। इदानीम् अवगतं। तस्मिन् समीकृते पिति च किति च प्रवर्तमानः विकल्पः विधिमुखेन सर्वत्र पाक्षिकं कार्यं सम्पादयति। सम्प्रसारणं पक्षे भवति इति। अवगतं वा? आम्। एवं च एतत् सूत्रं कुत्र प्रवृत्तं भवति इति चेत् अस्य सूत्रस्य मुख्यम् उदाहरणं किं भवति इति चेत् कुत्र भवति इति चेत् उभयत्र विभाषास्थले भवति। नवेति विभाषा इति सूत्रं, तस्य सूत्रस्य प्रधानं स्थानं कुत्र भवति इति चेत् उभयत्र विभाषास्थलेषु भवति। प्राप्तविभाषास्थलेषु अप्राप्तविभाषास्थलेषु केवलं विभाषा इत्यस्यैव उपस्थितिर्भवति, निषेधस्य उपस्थितिर्नास्ति तत्र, खलु? एवं वा? आं महोदय। एवं च यत्र उभयत्र विभाषा भवति तत्र इदं सूत्रं प्रवर्तते। अवगतं वा? आम्। अतः मध्ये एकः प्रश्नः आसीत्, तत्र न्यासकारः सम्यक् करोति, किमर्थमिदं सूत्रम् इति। किमर्थमिदं सूत्रं कुतः? इतः पठन्तु। ननु च वा शब्दः एव विकल्पार्थत्वेन लोके प्रसिद्धः। वा इति शब्दः लोके विकल्पार्थत्वेन प्रसिद्धः। देवदत्तो वा यज्ञदत्तो वा इति वदामश्चेत् तत्र कः अर्थः? विकल्पः। देवदत्तः वा अयं यज्ञदत्तो वा अयम् इति न ज्ञायते इति कृत्वा तत्र उभयोः विकल्पः भवति। तत्र वा इति शब्दः विकल्पार्थः, विकल्पार्थत्वेन लोके प्रसिद्धः एव वर्तते। प्रदेशेषु उपादीयमानः, यत्र यत्र प्रदेशेषु वा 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 इति भवति, अन्यतरस्यां वा विभाषा विकल्पः इति, तत्र सर्वत्र विकल्पकार्यं सम्पादयिष्यति। लोके यः अर्थः प्रसिद्धः एव अस्ति, तादृशस्य शब्दस्य शास्त्रेऽपि उपादानं किं साधयति इति चेत् लोके प्रसिद्धमर्थमेव प्रतिपादयति। लोके वा इत्यस्य विकल्पः अर्थः, शास्त्रेऽपि स विकल्पार्थः सम्पादितो भवति। सूत्रं करोति भवान् इति। प्रदेशेषु उपादीयमानः विकल्पेन कार्यं सम्पादयिष्यति। तथा हि प्राप्ते वा कार्ये विकल्पः क्रियताम्, अप्राप्ते वा कार्ये विकल्पः क्रियताम्, तत्र कुत्रापि दोषः न भवति। यदि प्राप्ते तत्र प्राप्तिरस्त्येव इति प्रतिषेधः एव पक्षे कर्तव्यः भवति। अथ अप्राप्ते तत्र प्राप्तिरूपकत्वात् प्रतिषेधस्य तामन्तरेण स न प्रयुज्यते इति विधिरेव पक्षे कर्तव्यः, न प्रतिषेधः। एतच्च उभयं वा शब्द एव शक्तः प्रयुज्यमानः सम्पादयितुं, तत् किमर्थम् इयं संज्ञा क्रियते इति न्यासकारः पृच्छति। अतः वृत्तिकारः किं वदति? उभयत्र विभाषायाम् उभयत्र विभाषा प्रयोजयन्ति। अस्य मुख्यं प्रयोजनं कुत्र अस्ति इति चेत् प्राप्तस्थले अप्राप्तस्थले नास्ति, उभयत्र विभाषास्थले अस्य सूत्रस्य उपयोगः अस्ति। अत्र उभयत्र विभाषाः प्रयोजयन्ति इति उक्तं वृत्तिकारेण। अवगतं वा? लोके वा इत्यर्थस्य प्राप्तविभाषास्थलेषु अप्राप्तविभाषास्थलेषु योजयन्ति। तत्र अर्थः सुकरः भवति, क्वचिदपि दोषः न भवति। विधिप्रदेशेषु प्राप्तस्थलेषु अप्राप्ततां
शास्ति, प्राप्त अप्राप्तस्थलेषु विधिं शास्ति, पक्षे विधिर्भवति इति उच्यते। एवं च वा इत्यनेनैव सर्वसिद्धे प्रदेशे वा इत्यनेनैव सर्वमिष्टं सिद्धं भवति। किमर्थमिदं सूत्रम् इति चेत् प्राप्ताप्राप्तस्थलेषु तु सिद्धं भवति, परन्तु यत्र उभयत्र विभाषा इष्यते तत्र न भवति। अवगतं वा? आं महोदय। एवं च शुशाव शुशुवतुः शुशुवुः, शिश्वाय शिश्वियतुः शिश्वियुः इति रूपं प्रदर्शितम्। इदानीं प्रक्रियां पश्यामः। शुशाव शिश्वाय, शुशाव इत्यत्र किं भवति? दोष्वि इति धातुः, तस्मात् लिट्लकारः, लिट्लकारस्य स्थाने नल् इति प्रत्ययः। अनन्तरं किं भवति? श्वी प्लस् नल्, इयं स्थिते विभाषा श्वेः इति सम्प्रसारणं प्राप्नोति। सम्प्रसारणं नाम किम्? एग्यणं सम्प्रसारणम्। यणः स्थाने यः इक् आदेशः भवति स सम्प्रसारणसंज्ञको भवति इत्युक्तम्। तत्र यण् वर्णः कः? अत्र श्वी इत्यत्र वकारः, तस्य स्थाने इग् इण् वर्णः, इग् वर्णः भवति। इग् वर्णः नाम वकारस्य स्थाने कः भवति? इग् वर्णः उकार, वकारस्य स्थाने उकारः। उकार इकारयोः मध्ये किं प्राप्नोति? पुनः यणादेशः प्राप्नोति खलु? परन्तु तं बाधित्वा इको यणचि इति एतं सूत्रं बाधित्वा सम्प्रसारणाच्च इति पूर्वरूपं भवति। सम्प्रसारणादुत्तरस्य अचि परतः पूर्वपर्योः स्थाने पूर्वरूपम् एकादेशो भवति। पूर्वं रूपं किम्? उकारः, तस्यैव एकादेशः, उकाररूपः एकादेशः भवति। इ प्लस् उ इस् इक्वल् टु उ। एवं उ प्लस् इ, क्षम्यताम्, उ प्लस् इ इति उ इत्येव भवति सम्प्रसारणाच्च इति पूर्वरूपं। तदनन्तरं शु अ इति अस्ति। इदानीं लिटि धातोरनभ्यासस्य इति द्विर्वचनं भवति। शु शु इति द्विर्वचनं भवति। शु शु अ। तदनन्तरं अकारः नल् अस्ति, नल् इत्यस्य अकारः नित्वात् अत्र वृद्धिं प्रापयति, अचोण्यति इति वृद्धिर्भवति। तदनन्तरं शु शौ इति भवति, औकारादेशः भवति, उकारस्य औकारादेशः। शु शौ अ। तदनन्तरम् आबादेशः शु अ, शुशाव इति रूपम्। एवं वा? अवगतं वा? कदा एतत् सर्वं सिद्ध्यते? शुशाव इति रूपं कदा? विभाषाश्वेः इति यदा सम्प्रसारणं भवति इति पक्षः। यदा सम्प्रसारणं भवति तदा श्वी इति इदानीं शु इति भवति। तदनन्तरं निर्वचनं, तदनन्तरं सर्वम् इष्टम्। अवगतं वा? इदानीं स एव धातुः, टुओष्वि इति धातुः, स एव प्रत्ययः, स एव आदेशः। श्वी नल् इति स्थिते यदा सम्प्रसारणं न भवति इति पक्षः, विभाषाश्वेः इति सम्प्रसारण अभावपक्षः, तदा श्वी इत्यस्य सम्प्रसारणं नास्ति। किं स्यात् इदानीं? धातोरनभ्यासस्य इति द्विर्वचनं। किं भवति? श्वी श्वी अ इति भवति। एवं वा? तत्र एकं सूत्रं वर्तते, लिट्यभ्यासस्य उभयेषाम् इति। तस्य अभ्यासस्य, श्वी इति अभ्यासस्य सम्प्रसारणं भवति लिटि परतः इति एकं सूत्रं वर्तते। तत्र पश्यन्तु कृपया, षष्ठाध्यायस्य प्रथमपादस्य तत् वचस्सुपि यजादीनां इति कथमं सूत्रं तत्? वचस्सुपि यजादीनां 15 वा 6 1 15 वचस्सुपि यजादीनां इति।
तदनन्तरं गृहीज्यावयव्यधि इति सूत्रं तदनन्तरं लिट्यभ्यासस्य उभयजं सप्तदशतमं सूत्रं 70 लिटिपरतः उभयेषां नाम वचिस्वपि इति उक्तानां धातूनां ग्रहीज्यावयव्यधि इति धातूनां ग्रहादीनां वचादीनां च किं भवति लिटिपरतः अभ्यासस्य संप्रसारणं भवति इति उच्यते। यजादिगणे श्वी धातुः पठितः खलु अयं यजादिगण पठितः श्वी इति धातुः उत्तरत्र संप्रसारणं न वा भवतु परन्तु अत्र तु संप्रसारणं भवत्येव अभ्यासस्य केन लिट्यभ्यासस्य उभयेषाम् इति लिट्यभ्यासस्य उभयेषाम् इति सूत्रेण संप्रसारणे प्राप्ते श्वयतेः लिटि अभ्यासलक्षणप्रतिषेधः इति एकः वार्तिकः वर्तते एकं वार्तिकं वर्तते क्षम्यताम् येन श्वयतेः श्वी धातोः लिटिपरतः यः अभ्यासलक्षणः संप्रसारणमस्ति तस्य प्रतिषेधो वक्तव्यः इति वार्तिकमेकं वर्तते तेन अभ्यासस्य अपि संप्रसारणं न भवति श्वी इत्येव भवति अभ्यासकार्याणि सर्वाणि भवन्ति इति चेत् वकारः लुप्यते हलादिशेषः इत्यनेन तेन शी श्वी इति स्थितिः इदानीम् अचोयिनिटि इति उत्तर श्वी इति उत्तरखण्डस्य वृद्धिः शी श्वै अनन्तरम् आयादेशः शी श्वाय शिश्वाय इति रूपम् अवगतं वा? आं महोदय अवगतं वा? शुशाव इति संप्रसारणपक्षे शिश्वाय इति संप्रसारणपक्षे श्वयतेः लिट्लकारः श्वी धातोः सर्वत्र रूपद्वयं भवति खलु संप्रसारण अभावः इति भाषाश्वेः एकं रूपं किं भवति संप्रसारण अभावपक्षे शिश्वाय शिश्वियतुः शिश्वियुः शिश्वयिथ शिश्वीयथुः शिश्विय शिश्वाय शिश्वय शिश्वीव शिश्वीम संप्रसारणपक्षे शुशाव शुशुवतुः शुशुवुः शुशविथ शुशुवथुः शुशुव शुशाव शुशव शुशुविव शुशुविम अवगतं वा? अत्र शिश्वाय इत्यत्र आयादेशः वृद्धिः आयादेशः शुशाव इत्यत्र वृद्धिः औ संप्रसारणे कृते शूषु तदनन्तरं वृद्धौ कृते शूषौ अशुशाव इति रूपम् आवादेशः अत्र आयादेशः अत्र संप्रसारण अभावः शिश्वाय इत्यत्र शुशाव इत्यत्र संप्रसारण विधिः श्वीयतुः इत्यत्र संप्रसारण अभावे इयङ्गादेशः अचिष्णु धातु अचिष्णु धातु भ्रुवां योर्यं न तत्र तस्मात् यरनेकाचो असंयोगपूर्वस्य अनेकाचः अचिष्णु धातु यणादेशः किल एरनेकाचित् यणादेशः प्राप्नोति बाधित्वा किमपि सूत्रं स्यात् एरनेकाचो संयुक्तस्य अचिष्णु धातु भ्रुवं न भवति अच् परकत्वं नास्ति किल अतुस् अतुस् तदेव अस्ति अत्र एरनेकाच इति नास्ति अचिष्णु धातु भ्रुवाम् इत्यनेन अत्र इयङ्गादेशः शिश्वी अतुस् शिश्वीयतुः इयङ्गादेशः शिश्वीयुः अत्रापि गुणस्य प्रतिषेधः भवति उस् लिट् उस् किमस्ति कित् अस्ति अतः गुणो न भवति पुनः अत्र इयङ्गादेशः शिश्वीयुः
सर्वत्र एवं। शिश्वयिथ इत्यत्र गुणः अयादेशः इडागमः थल् शिश्वयिथ। शिश्वीयथुः इत्यत्र पुनः यङ्गादेशः शिश्वीय अ इत्यस्मिन् परे यङ्गादेशः। शिश्वाय शिश्वय इत्यत्र निद्विकल्पः नलुत्तमो वा इति सूत्रेण, अतः तत्र वृद्धिविकल्पः। शिश्वाय इत्यत्र वृद्धिः भवति, नलुत्तम उत्तमः नल् नित् वा भवति इति सूत्रार्थः। नल् उत्तमः निद् वा, अतः नित्वपक्षे वृद्धिः, नित्व अभावपक्षे वृद्ध्यभावः अयादेशः। गुणः अयादेशः। शिश्वय शिश्वीव शिश्वीम अत्रापि यङ्गादेशः। अत्रापि एवम् उवङ्गादेशः। शुशुवतुः उवङ्। शुशाव इत्यत्र वृद्धिः अवादेशः। शुशुवतुः इत्यत्र उवङ्गादेशः। शुशुवुः उस् उवङ्गादेशः। शुशविथ गुणः अवादेशः। शुशविथ इडादि हल्। शुशुवथुः उवङ्गादेशः शुशुव अत्रापि तथैव। शुशाव शुशव अत्रापि नलुत्तमो वा इति निद्विकल्पः। यदा वृद्धिः तदा शुशौ आव्, यदा वृद्धिर्नास्ति तदा शुशो अ शुशव अ शुशव शुशाव शुशव। यदा नित्वं तदा वृद्धिः, यदा नित्वं नास्ति तदा गुणः। गुणे कृते अवादेशः, वृद्धौ सति आवादेशः। शुशाव इति वृद्धौ, शुशव इति गुणे। शुशुविव शुश्रुविम इति एवम्। अवगतं वा? आम्। एवं च नवेति विभाषा इति सूत्रम् अत्र सम्पन्नं भवति। नाम अनेन सूत्रेण अस्माभिः किं किं ज्ञातम् इति चेत् इति करणः यत्र यत्र प्रयुज्यते तत्र सर्वत्र अस्मिन् शास्त्रे अर्थस्य अवगमनम्, अर्थस्य ग्रहणं कर्तव्यम् इति ज्ञातम्। अन्यच्च विभाषा यत्र यत्र भवति तत्र आदौ उभयत्र विभाषास्थलेषु आदौ निषेधः प्रवर्तते, पश्चात् विकल्पः भवति। तादृशेषु उभयत्र विभाषास्थलेषु एव नवेति विभाषा इति सूत्रं गच्छति। अन्यत्र लोकप्रसिद्धः विकल्पः तेन एव कार्यं सिद्ध्यति। लोकप्रसिद्धेनैव वा इति विकल्पेन तत्र सर्वत्र कार्यं सिद्ध्यति। इदं सूत्रं किमर्थम् आरब्धम् इति चेत् उभयत्र विभाषास्ते आदौ निषेधः प्रवर्ततां, तदनन्तरं विकल्पः इति एवमर्थम् इदं सूत्रम् आरब्धम्। तस्य किं प्रयोजनं, कुत्र प्रयोजनमस्ति अस्य इति चेत् विभाषाश्वेः इत्यादिषु अस्य सूत्रस्य उपयोगः अस्ति। अवगतं वा? आं महोदय। अत्र समापयामः वा? आम्। अस्तु, धन्यवादः महोदय। धन्यवादः।